नमो नमः। एकादशी कक्षा संस्कृतम् आह्लादः। तृतीय पाठः शरण्यः शिबिः। मौखिकी परीक्षेसाठी हा पाठ कसा पाठ करायचा हे आपण आता पाहूया। तथा च पूर्वं राजा भूत् तपस्वी करुणापरः तथा च पूर्वं राजा भूत् तपस्वी करुणापरः तथा च पूर्वं राजा भूत् तपस्वी करुणापरः दाता धीरशिविर्नाम सर्वसत्त्वाभयप्रदः दाता धीरशिविर्नाम सर्वसत्त्वाभयप्रदः तथा च पूर्वं राजा भूत् तपस्वी करुणापरः दाता धीरशिविर्नाम सर्वसत्त्वाभयप्रदः तथा च पूर्वं राजा भूत् तपस्वी करुणापरः दाता धीरशिविर्नाम सर्वसत्त्वाभयप्रदः। द्वितीयः श्लोकः। तं वञ्चयितुमिन्द्रोऽथ कृत्वा शेन वपुः स्वयं तं वञ्चयितुमिन्द्रोऽथ कृत्वा शेन वपुः स्वयं मायाकपोतवपुषं धर्ममन्वपतद्रुतम् तं वञ्चयितुमिन्द्रोऽथ कृत्वा शेन वपुः स्वयं मायाकपोतवपुषं धर्ममन्वपतद्रुतम् तं वञ्चयितुमिन्द्रोऽथ कृत्वा शेन वपुः स्वयं मायाकपोतवपुषं धर्ममन्वपतद्रुतम्। तृतीयः श्लोकः। कपोतश्च भयात् गत्वा शिबेरङ्कमशिश्रियत् मनुष्यवाचाशेनोथ सतं राजानमब्रवीत् कपोतश्च भयात् गत्वा शिबेरङ्कमशिश्रियत् मनुष्यवाचाशेनोथ सतं राजानमब्रवीत् कपोतश्च भयात् गत्वा शिबेरङ्कमशिश्रियत् मनुष्यवाचाशेनोथ सतं राजानमब्रवीत्। चतुर्थः श्लोकः। राजन् भक्ष्यमिदं मुञ्च कपोतं क्षुधितस्य मे राजन् भक्ष्यमिदं मुञ्च कपोतं क्षुधितस्य मे अन्यथा मामृतं विद्धि कस्ते धर्मस्ततो भवेत् अन्यथा मामृतं विद्धि कस्ते धर्मस्ततो भवेत् राजन् भक्ष्यमिदं मुञ्च कपोतं क्षुधितस्य मे अन्यथा मामृतं विद्धि कस्ते धर्मस्ततो भवेत् राजन् भक्ष्यमिदं मुञ्च कपोतं क्षुधितस्य मे
अन्यथा मामृतं विद्धि कस्ते धर्मस्ततो भवेत्। पंचमः श्लोकः। ततः शिबिरुवाचैनम् एष मे शरणागतः एष मे शरणागतः। ततः शिबिरुवाचैनमीश मे शरणागतः ततः शिबिरुवाचैनमीश मे शरणागतः। अत्याज्यस्तद्ददाम्यन्यन् मांसमेतत्समं तव अत्याज्यस्तद्ददाम्यन्यन् मांसमेतत्समं तव अत्याज्यस्तद्ददाम्यन्यन् मांसमेतत्समं तव। ततः शिबिरुवाचैनमेष मे शरणागतः अत्याज्यस्तद्ददाम्यन्यन् मांसमेतत्समं तव। ततः शिबिरुवाचैनमेष मे शरणागतः अत्याज्यस्तद्ददाम्यन्यन् मांसमेतत्समं तव। शेनो जगाद यद्देवम् आत्ममांसं प्रयच्छ मे शेनो जगाद यद्देवमात्ममांसं प्रयच्छ मे शेनो जगाद यद्देवमात्ममांसं प्रयच्छ मे। तथेति तत्प्रहृष्टः सन् स राजा प्रत्यपद्यत तथेति तत्प्रहृष्टः सन् स राजा प्रत्यपद्यत। शेनो जगाद यद्देवमात्ममांसं प्रयच्छ मे तथेति तत्प्रहृष्टः सन् स राजा प्रत्यपद्यत। शेनो जगाद यद्देवमात्ममांसं प्रयच्छ मे तथेति तत्प्रहृष्टः सन् स राजा प्रत्यपद्यत। सप्तमः श्लोकः। यथा यथा च मांसं त्वम् उत्कृत्यारोपयन् नृपः यथा यथा च मांसं स्वमुत्कृत्यारोपयन् नृपः तथा तथा तुलायां च कपोतोऽभ्यधिको भवत् तथा तथा तुलायां च कपोतोऽभ्यधिको भवत्। यथा यथा च मांसं स्वमुत्कृत्यारोपयन् नृपः तथा तथा तुलायां च कपोतोऽभ्यधिको भवत्। यथा यथा च मांसं स्वमुत्कृत्यारोपयन् नृपः तथा तथा तुलायां च कपोतोऽभ्यधिको भवत्। अष्टमः श्लोकः। ततः शरीरं सकलं तुलां राजाध्यरोपयत् ततः शरीरं सकलं तुलां राजाध्यरोपयत्। साधु साधु समं त्वेतत् दिव्या वागुदभूत्ततः साधु साधु समं त्वेतत् दिव्या वागुदभूत्ततः। ततः शरीरं सकलं तुलां राजाध्यरोपयत् साधु साधु समं त्वेतत् दिव्या वागुदभूत्ततः। ततः शरीरं सकलं तुलां राजाध्यरोपयत्
साधु साधु समं त्वेतद्दिव्या वागुदभूततः। नवमः श्लोकः। इन्द्रधर्मौ ततः त्यक्त्वा रूपं शेनकपोतयोः इन्द्रधर्मौ ततः त्यक्त्वा रूपं शेनकपोतयोः तुष्टावक्षत देहं तं राजानं चक्रतुशिबिं तुष्टावक्षत देहं तं राजानं चक्रतुशिबिं दत्त्वा चास्मै वरान्यन्यांस् तावन्तर्धानमीयतुः दत्त्वा चास्मै वरान्यन्यांस्तावन्तर्धानमीयतुः इन्द्रधर्मौ ततः त्यक्त्वा रूपं शेनकपोतयोः तुष्टावक्षत देहं तं राजानं चक्रतुशिबिं दत्त्वा चास्मै वरानन्यांस्तावन्तर्धानमीयतुः इन्द्रधर्मौ ततः त्यक्त्वा रूपं शेनकपोतयोः तुष्टावक्षत देहं तं राजानं चक्रतुशिबिं दत्त्वा चास्मै वरानन्यांस्तावन्तर्धानमीयतुः। अशा प्रकारे या पाठातले कोणतेही 5 श्लोक आपण मौखिकी परीक्षेला म्हणू शकतो.